अपरे नियताहाराः। अपरे नियताहाराः। प्राणान् प्राणेषु षु, like षण्मुखश। प्राणान् प्राणेषु जुह्वति। जुह्वति। प्राणान् प्राणेषु जुह्वति। अपरे नियताहाराः प्राणान् प्राणेषु जुह्वति। सर्वेऽप्येते। सर्वेऽप्येते यज्ञविदः। यज्ञविदः। सर्वेऽप्येते यज्ञविदः। यज्ञक्षपित। యక్ you have to join. యజ్ఞక్షపిత। యక్ చేర్చాలి। యజ్ఞక్షపిత కల్మషాః। ష లైక్ షణ్ముఖ। యజ్ఞక్షపిత కల్మషాః। సర్వేప్యేతే యజ్ఞవిదః యజ్ఞక్షపిత కల్మషాః। अपरे नियताहाराः। अपरे नियताहाराः। अपरे नियताहाराः। प्राणान् प्राणेषु जुह्वति। प्राणान् प्राणेषु जुह्वति। प्राणान् प्राणेषु जुह्वति। अपरे नियताहाराः। प्राणान् प्राणेषु जुह्वति। अपरे नियताहाराः। प्राणान् प्राणेषु जुह्वति। अपरे नियताहाराः। प्राणान् प्राणेषु जुह्वति। सर्वेऽप्येते यज्ञविदः। सर्वेऽप्येते यज्ञविदः। सर्वेऽप्येते यज्ञविदः। यज्ञक्षपितकल्मषाः। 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 सर्वेऽप्येते यज्ञविदः। यज्ञक्षपितकल्मषाः। सर्वेऽप्येते यज्ञविदः। यज्ञक्षपितकल्मषाः। सर्वेऽप्येते यज्ञविदः। यज्ञक्षपितकल्मषाः। अपरे नियताहाराः। प्राणान् प्राणेषु जुह्वति। सर्वेऽप्येते यज्ञविदः। यज्ञक्षपितकल्मषाः। अपरे नियताहाराः। प्राणान् प्राणेषु जुह्वति। सर्वेऽप्येते यज्ञविदः। यज्ञक्षपितकल्मषाः। अपरे नियताहाराः। प्राणान् प्राणेषु जुह्वति। सर्वेऽप्येते यज्ञविदः। यज्ञक्षपितकल्मषाः। Apare, some others, niyataharaha, by limiting or restricting Their intake of food. Pranan praneshu, the life energy into the life itself. Juhvati, they offer it up. Ete yajna vidaha, these type of knowledgeable people who know about the different types of yajnas, these seekers, sarve api, all of them, yajna kshapita kalmashaha, by performance of various different types of yajnas or sacrificial offerings, destroy their sins. Some sacrifice their intake of certain foods. By limiting intake to only certain foods at certain times, they control the movement of the vital airs within their bodies. All those who know, follow, and master the various types of sacrificial rites get their sins destroyed. Apare marikondaru niyataharaha, ఆహారాన్ని నియమితంగా స్వీకరించి, ప్రాణాన్ ప్రాణేషు, ప్రాణాలను ప్రాణాలయందే, జుహ్వతి, హోమం చేస్తారు. ఏతే యజ్ఞవిదః, యజ్ఞాల గురించి తెలిసిన వారు, ఇటువంటి సాధకులు, సర్వే అపి, అందరూ కూడా, యజ్ఞక్షపిత కల్మషాః, తమ తమ వివిధ రకాలైన యజ్ఞాల ద్వారా తమ పాపాలను పోగొట్టుకుంటూ ఉంటారు. మరికొందరు ఆహారము యందు నియమాన్ని పాటిస్తూ వాయువులను ఇతర వాయువులలో ఆహుతిని ఇస్తున్నారు. అనగా ఏ ఏ వాయువును జయిస్తున్నారో ఆయా వాయువులను ఇతర వాయువులలో హోమం చేస్తున్నారు. ఇట్టి యజ్ఞాలను తెలుసుకున్నవారు, ఆచరించిన వారు పాప విముక్తులవుతారు. అపరే నియతాహారాః, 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 ప్రాణాన్ ప్రాణేషు జుహ్వతి, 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 అపరే నియతాహారాః, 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 ప్రాణాన్ ప్రాణేషు జుహ్వతి, సర్వేప్యేతే యజ్ఞవిదః, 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 यज्ञक्षपितकल्मषाः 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 सर्वेऽप्येते यज्ञविदः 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 यज्ञक्षपितकल्मषाः अपरे नियताहाराः प्राणान् प्राणेषु जुह्वति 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 सर्वेऽप्येते यज्ञविदः यज्ञक्षपितकल्मषाः।